chapter 11, sloka 14. ततः स विस्मयाविष्ट है, ततः स विस्मयाविष्ट है, ततः स विस्मयाविष्ट है। हृष्टरोमा धनञ्जयः, हृष्टरोमा धनञ्जयः, हृष्टरोमा धनञ्जयः। ततः स विस्मयाविष्टः, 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 हृष्टरोमा धनञ्जयः। प्रणम्य शिरसा देवम्, प्रणम्य शिरसा देवम्, प्रणम्य शिरसा देवम्। कृताञ्जलिरभाषत्, कृताञ्जलिरभाषत्, कृताञ्जलिरभाषत्। प्रणम्य शिरसा देवम्, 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 कृताञ्जलिरभाषत्। ततः स विस्मयाविष्टः, हृष्टरोमा धनञ्जयः। प्रणम्य शिरसा देवम्, कृताञ्जलिरभाषत्। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.